स्मै श्रीगुरवे नमः शरीरं सुरूपं यथा वा कदत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्च तथक् किं तथक् किं तथक् किं तथक् किं तथक् किं तथक् किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतत् तथक् किं तथक् किं तथक् किं तथक् किं तथक् किं तथक् षडङ्गादिवेदो मुखेशास्त्रविद्या कवित्वादिगत्यं सुपत्यं करोति मनस्

किं तत किम् क्षमामण्डलेवूपभूपालवृन्दै सदा जगत्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्न लग्नं गुरोरङ्ग्रिपद्मे तथक् किं तथक् किं तथक् किं तथक् किं तथक् किं तथक् किं तथक् भोगेन योगेन वाजिराजो न कान्तामुखेनैव वित्तेषु चित्तं मनश्च न रग्नं गुरोरङ्गिपद्मे तथक् किं तथक् किं तथक् किं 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 अरण्ये न वा स्वस्य गेहे न कारे न देहे मनोवर्तते मेत्वनर्के मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे तथक् किं तथक् किं तथक् किं तथक् किं तथक् किं अनर्ग्याणि रत्नानि भुक्तानि सम्यक् समालिङ्गिता कामिनि यामिनीषु मनश्चेदलग्नं गुरोरङ्गिपद्मे तथक् किं तथक् किं तथक्